हरि ओम। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठमं विक्रमेवं च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यम्य पठेन्नरा न च विघ्नभयं तस्य सर्वसिद्धिकर प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडरुमासे फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टभ्यो ब्राह्मणे वश्य लिखित्वाया समर्पयेत तस्य विद्या वयेत् सर्वा गणेशस्य प्रसादता इति श्री नारद पुराणे संकटनाशनं गणपति स्तोत्रं संपूर्णं। श्री सीतारामचन्द्रार्पणमस्तु। शुभं भवतु शुभं भवतु शुभं भवतु।